నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం, సుస్వాగతం. సూర్యనారాయణ యొక్క ఆరాధన చేస్తే మొండి రోగాలు, తీరని వ్యాధులన్నీ తొలగిపోతాయి. ఈ సూర్యాష్టకాన్ని సూర్య భగవానుడికి అభిముఖంగా నిల్చొని రాగి పాత్రలో సూర్యునికి అర్ఘ్యమిస్తూ 7 మార్లు ఈ సూర్యాష్టక స్తోత్రాన్ని పఠించిన వారి యొక్క సర్వ రోగాలను హరించి వేస్తాడు సూర్య భగవానుడు. కనుక ఈ స్తోత్రాన్ని 7 మార్లు వినండి, పఠించండి. సూర్యానుగ్రహానికి పాత్రలవ్వండి. సాంబా ఉవాచ ఆదిదేవా నమస్తుభ్యం ప్రసీద మమ భాస్కర దివాకర నమస్తుభ్యం ప్రభాకర నమోస్తుతే సప్తాశ్వారథమారూఢం ప్రచండకశ్యపాత్మజం శ్వేతపద్మధరం దేవం తం సూర్యం ప్రణమామ్యహం లోహితం రథమారూఢం సర్వలోకపితామహం సర్వపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानं तं सूर्यं प्रणमाम्यहं बन्दूकपुष्पसङ्काशं हरकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आवेशं मधुपारं च यकरोतिरभिर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि एतज्जन्तिरभिर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति इति सूर्याष्टकं सम्पूर्णम्। अम्बा उवाच आदिदेवा नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं ప్రభాకర నమోస్తుతే సప్తాశ్వారథమారూఢం ప్రచండకశ్యపాత్మజం శ్వేతపద్మధరం దేవం తం సూర్యం ప్రణమామ్యహం లోహితం రథమారూఢం సర్వలోకపితామహం సర్వపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानं तं सूर्यं प्रणमाम्यहं बन्दूकपुष्पसङ्काशं हरकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आवेशं मधुपारं च यकरोतिरभिर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि एतज्जन्तिरभिर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति इति सूर्याष्टकं सम्पूर्णम्। अम्बा उवाच आदिदेवा नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं ప్రభాకర నమోస్తుతే సప్తాశ్వారథమారూఢం ప్రచండకశ్యపాత్మజం శ్వేతపద్మధరం దేవం తం సూర్యం ప్రణమామ్యహం లోహితం రథమారూఢం సర్వలోకపితామహం సర్వపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजसां पुञ्जं
वायुमाकाशमेव च प्रभुं च सर्वलोकानं तं सूर्यं प्रणमाम्यहम्। बन्दूकपुष्पसङ्काशं हरकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आवेशं मधुपारं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि एतज्जन्ति रविर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति। इति सूर्याष्टकं सम्पूर्णम्। अम्बा उवाच आदिदेवा नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वारथमारूढं प्रचण्डकश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानं तं सूर्यं प्रणमाम्यहम्। बन्दूकपुष्पसङ्काशं हरकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आवेशं मधुपारं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि एतज्जन्ति रविर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति। इति सूर्याष्टकं सम्पूर्णम्। अम्बा उवाच आदिदेवा नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वारथमारूढं प्रचण्डकश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानं तं सूर्यं प्रणमाम्यहम्। बन्दूकपुष्पसङ्काशं हरकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आवेशं मधुपारं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता श्रीतैलमधुमांसानि एतज्जन्ति रविर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति। इति सूर्याष्टकं सम्पूर्णम्। अम्बा उवाच आदिदेवा नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते।
सप्ताश्वारथमारूढं प्रचण्डकश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानं तं सूर्यं प्रणमाम्यहम्। बन्दूकपुष्पसङ्काशं हरकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आवेशं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता। श्रीतैलमधुमांसानि एतज्जन्ति रविर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति। इति सूर्याष्टकं सम्पूर्णम्। नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वारथमारूढं प्रचण्डकश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानं तं सूर्यं प्रणमाम्यहम्। बन्दूकपुष्पसङ्काशं हरकुण्डलभूषितम् एकचक्ररथं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगत्कर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आवेशं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता। श्रीतैलमधुमांसानि एतज्जन्ति रविर्दिने न व्याधिशोकदारिद्र्यं सूर्यलोकं स गच्छति। इति सूर्याष्टकं सम्पूर्णम्।